ॐ हिरण्यवर्णां हरिणी सुवर्णरजसृजाम चन्द्राम् लक्ष्मी जातवेदोम आवह ॐ ताम् आवह जातवेदो लक्ष्मी मनपगा अस्म हिण्यम विन्द्यम गुषाणअुपूर्वाथमद्यांह हस्तिनाद प्रबोदिनीं श्रििय देवी मोप्रव श्रिमा देवी जुषताम ओं कामता हिरण्य प्रकारा आदरा जुलतीं तृप्तापयती पद्मी स्थिता पद्मी हों पर श्रिय ओं चंद्रा प्रभस यशसा जुलतीं श्रििय देवजुष्टामुदाराम तां पद्मिनी शरणमहं प्रपद्ये लक्ष्मीर्नष्ट्वा त्वारुणे ॐ आदित्यवर्णे तपसो धिजातो वनस्वति स्वरुक्षोत्त बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः ॐ उपेन्तु मा देवसकः कीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रिस्मिन् कीर्ति मृद्दी ददातु मे ॐ शुक्तिं सा शुक्ति पाला जेषा लक्ष्मी नाश्म्यहम अभूतिम समृद्धि चर्वा निर्गुण मे गृहत ओं गंधद्वार दुरादर्शा सर्वभूतानाम करीषणी ईश्वरीश्यम ओं मनसा कामाकुति वाचा सत्यम शिमहि पशुनास्य श्रेयताय ॐ कर्दमेन प्रजाभूता मयि सम्भवृश वासै मे कुले मातरम् पद्ममालिनीम् ॐ आपहा सृजन्तोऽस्निग्धाग्नि चिकिलितवस मे गृहे नीचदेवी मातरम् श्रियं वासय मे कुले ॐ आद्रां पुष्करणीं पुष्टिं सुवर्णां हेम मालिनीम् सूर्यां हिरण्यमयि लक्ष्मीं जातवेदोम आवह ॐ आद्रा यष्कर्णीयष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मी जातवेदो आवह ॐ ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं स प्रभुतं गाव दाश्वान् विन्द्यं पुरुषान अहम् शुचि प्रयंतो भूतवा जुहु यादा जान दन श्रिय पंच रशिष्य श्री काम सततम जपेतम पद्म पद्म पदमाक्षि तन्मे तजसी पद्माक्षी ऐन सौख्यम लभाम्यम अश्वदाई गोदाए धनदाए महाधने धनम लवता दैवी सर्व पद्मानने पद्म पद्य पत्रे पद्मप्रिये पद्मदलाय पद्म दलाय ताक्षी विश्व प्रिय विश्व मन नुकुल पाद पद्म मई सन्निधत्व पुत्र पौत्र धनम धान्यम हस्तश्वादी गे रतम प्रजा नवसी माता ईश्व मंत्रु कर धनम अग्निर्धनम वायुर्धनम सूर्यो वसुहा धनमेन्द्र बृहस्पति वर्णम धनमस्तु मे सोमं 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 पिबतु सो धनस्य सोमिनो यं ददातु सोमिना न क्रोधो न च मासर्य न लोभो नाशुभामति ना ना भवन्ति कृतपुण्यानाम् भक्तान्नाम् श्रीसुक्तम् जपेतं सरसीजनीले सरोजहस्ते धौलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोन्न त्रिभुनभूति करि प्रसीद विष्णुपत्नी शमान् देवि माधवीं माधवप्रियाय लक्ष्मीं प्रिय सखीं देवीं नमाम्य चूत वल्लभातम मालक्ष्मै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् आनन्दः कर्दमः श्री चक्रिते इति विश्वृतः ऋषेश्च श्रीः पुत्रः श्रीं देवी देवतामतः ऋण रोगादि दारिद्रं प्राप्तश्चम अपमृत्तवाह भयो क्लेशो मनस भय शोको मनस तापानशन्तु मम सर्वदा श्री वर्चसो माईष्यम आरोग्यं मा विधातम धनम् धान्यम् पशुम् बहुपुत्रलाभं शतसंवर्षं दीर्घ आयुः इति श्रीसूक्तम् समाप्तम्